हर हर महादेव। सभी सज्जनों को कोटि कोटि वंदन अभिनंदन। आज हम सब लोग रुद्राष्टाध्यायी पाठ के चतुर्थ अध्याय को श्रवण करेंगे। ओम श्री गणेशाय नमः। ओम श्री सांब सदाशिवाय नमः। अथ रुद्राष्टाध्यायी पाठः चतुर्थो अध्यायः। हरिः ओम। बिभ्राट् बृहत्पिबतु सोम्यं मध्वायुर्ददज्ञपतावविहृतं वातजूतो जो अभिरक्षतित्मना प्रजाः पुपोख पुरुधा विराजते। उद्युतं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेना पावकक्षसा भुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि। देव्यावध्वर्जु आगतगुं रथेन सूर्यत्वचा मध्वा जज्ञगुं समञ्जाथे तं प्रज्ञथा यं वेनश्चित्रं देवानां तं प्रज्ञथा पूर्वथा विश्वथे मथा ज्येष्ठतातिं बर्हि खदगुं स्वर्विदं प्रतीचीनं व्रजनन्दोहसे धुनिमा सुञ्जयन्तमनुया सुवर्धसे। अयं वेनश्चोदयत्पुष्णिगर्भा ज्योतिर्जरायु रजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति। चित्रं देवानामुदगादनेकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तुखश्च आन इडाभिर्विदथे सुषस्ति विश्वानरः सविता देव एतु। अपि यथा जुवानो मत्सथानो विश्वं जगदभिपित्वे मनीखा जदद्दकच्च वृत्तहन्नुदगा अभिसूर्य सर्वं तदिन्द्रते वसे। तरणिर्विश्वदरे सतो ज्योतिष्कृदसि सूर्य विश्वमाभासिरोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं सञ्जभार जद्देदयुक्तहरितः सधस्थाद्दाद्रात्रिवासस्तनुते सीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुतेद्योरूपस्थे। अनन्तमन्यद्रुषदस्य पाजः कृष्णमन्यद्धरितः सम्भरन्ते बडमहा असि सूर्यबडादित्यमहा असि महस्ते सतो महिमापनस्य ते धा देव महा असि बट्सूर्यस्रवसा महा असि सत्रा देव महा असि मनहा देवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्ष्यत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम् अद्या देवा उदिता सूर्यस्य निरगुं हसः विप्रीता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौहौ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतन्मृतञ्च हिरण्येन सविता रथेना देवो जाति भुवनानि पश्यन्। हरिः ओम।